मित्राणि नमस्कारः। दशमकक्ष्यायाः मणिका इति संस्कृत पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं दशमकक्ष्यायाः चतुर्थपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति नास्ति त्यागसमं सुखम्। अधुना पाठस्य परिचयं पश्यामः। मित्राणि, प्रस्तुत पाठ्यांशः जातकमाला इति पुस्तकात् स्वीकृतः। अस्मिन् पुस्तके बुद्धस्य पूर्वजन्मनः विविधाः कथाः सन्ति। अस्य लेखकः अस्ति आर्यशूरः। शिवजातक आधारिताम् एताम् कथाम् अधुना पठामः। अधुना पाठे विद्यमानानां पदानां अर्थम् अवगच्छामः। प्रथमं पाठस्य शीर्षकं पठामः। पाठस्य नाम अस्ति नास्ति त्यागसमं सुखम्। त्यागसमं, त्यागेन समं इति विग्रहः, अर्थात् त्यागसदृशम्। त्यागेन इत्यत्र त्याग इति अकारान्तपुल्लिङ्गशब्दः, तृतीया विभक्तिः, एकवचनम् अस्ति, अर्थात् त्यागभावनया। समम् इत्यत्र सम् इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् इव अथवा समानम्। सुखम् इत्यत्र सुख इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं वर्तते, अर्थात् आनन्दः। नास्ति न अस्ति इति विच्छेदः, न वर्तते इत्यर्थः। अधुना अस्य वाक्यस्य भावावबोधनं कुर्मः। न अस्ति अर्थात् न वर्तते। किं न अस्ति? सुखं न अस्ति। केन समानं सुखं न अस्ति? त्यागेन समानं सुखं न अस्ति, अर्थात् अस्मिन् संसारे त्यागः सर्वश्रेष्ठः अस्ति, अनेन समं किमपि सुखं नास्ति इति। पाठस्य आरम्भे संवादः अस्ति। प्रथमं तं संवादं पठामः। सोम, पश्य एतच्चित्रम्। अतीव सुन्दरम्। एतत्तु अजन्तागुहानां चित्रं प्रतीयते। आम्, महाराष्ट्रप्रदेशे स्थिताः एताः अजन्तागुहाः एव। अहो, दृष्टम्। अत्र तु अनेकजातकचित्राणि उट्टङ्कितानि सन्ति। जातकं किं भवति? अहं न जाने, आचार्यं पृच्छामः। गुरुवरा, जातकं किं भवति? जातकम् अर्थात् जन्म। जातकमाला इति नाम्नि पुस्तके भगवतः बुद्धस्य पूर्वजन्मनः विविधाः कथाः सन्ति। एतासु परहिताय सर्वस्वं त्यक्तव्यम् इत्येव शिक्षितम्। एतादृशीम् एकां कथां कथयामि। एवं वयम् एतादृशीं कथां श्रोतुम् उत्सुकाः। श्रूयतां तावत् बौद्धाचार्यस्य आर्यशूरस्य जातकमालायाः शिविजातक आधारिता एषा कथा। नास्ति त्यागसमं सुखम्। अथ एकदा भगवान् बोधिसत्त्वः बहुजन्मार्जितपुण्यफलैः शिवीनां राजा बभूव। स बाल्यात् एव वृद्धोपसेवी, विनयशीलः, शास्त्रपारङ्गतः च आसीत्। जनकल्याणकर्मसुरतः असौ पुत्रवत् प्रजाः पालयति स्म। कारुण्य औदार्यादिसद्गुणोपेतः स नगरस्य समन्ततः धनधान्यसमृद्धाः
दानशालाः अकारयत्। तत्र अर्थिनां समूहः अन्नपानवसनरजतसुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य सन्तुष्टः अभवत्। राज्ञः दानशीलताम् आकर्ण्य देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। अथ कदाचित् दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। मम अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते, नूनं ते दानवीराः सौभाग्यशालिनः, यान् याचकाः शरीरस्य अङ्गानि अपि याचन्ते। एवं राज्ञः स्वेषु गात्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्माण्डं व्याकुलं सञ्जातम्। राज्ञी एवं विचारयति सति तस्य दानशीलतां परीक्षितुं देवाधिपतिः शक्रः नेत्रहीनयाचकस्य रूपं धारयित्वा तत्पुरतः अवदत्। हे राजन्, भवतः दानवीरताम् आकर्ण्य आशान्वितः भवत्समीपम् आगतोऽस्मि। देव, रविशशिताराम्डलभूषितं जगत् एतत् कथमिव पश्येयं चक्षुर्हीनः? राजा उवाच, भगवन्, भवन्मनोरथं पूरयित्वा आत्मानम् अनुग्रहीतं कर्तुमिच्छामि, आदिश्यतां, किं करवाणि? विप्रः उवाच, यदि भवान् प्रीतः तदा त्वत्तः एकस्य चक्षुषः दानमिच्छामि, येन मम लोकयात्रा निर्बाधा भवेत्। तत् श्रुत्वा राजा अचिन्तयत्। लोके चक्षुर्दानं दुष्करमेव, नूनं ईदृशं दानम् इच्छन् अयं याचकः केनापि प्रेरितः स्यात्, अथवा भवतु नाम, किं बहुचिन्तनेन? इति विचार्य राजा अभाषत, भो मित्र, किमेकेन चक्षुषा, अहं भवते चक्षुर्द्वयमेव प्रयच्छामि इति। राज्ञः नेत्रदानार्थं निश्चयं ज्ञात्वा अमात्याः विषण्णाः भूत्वा अवदन्, महाराज, अलम् एतावता दुःसाहसेन प्रभूतं धनमेव दीयताम्। अथ स राजा तान् उवाच, दास्यामीति प्रतिज्ञाय योऽन्यथा कुरुते मनः कार्पण्या निश्चितमतेः कः स्यात् पापतरस्ततः। नाहं स्वर्गं मोक्षं वा कामये, किन्तु आर्तानां परित्राणाय एव मे निश्चयः, अस्य याञ्चा वृथा मा अस्तु। इत्युक्त्वा स राजा वैद्योक्तविधिना नीलोत्पलम् इव एकं चक्षुः शनैः अक्षतम् उत्पाट्य प्रीत्या याचकाय समर्पितवान्। सः अपि तत् नेत्रं यथास्थानम् अस्थापयत्। ततो महीपालः द्वितीयं नेत्रमपि शनैः निष्कास्य तस्मै ददौ। अथ विस्मितः शक्रः अचिन्तयत्, अहो धृतिः, अहो सत्त्वम्, अहो सत्त्वहितैषिता, नायं चिरं परिक्लेशम् अनुभवितुम् अर्हति, अतः प्रयतिष्ये चक्षुषोऽस्य पुनः प्रत्यारोपणाय इति। कतिपयैः दिनैः व्रणविरोपणे जाते एकदा राजा सरोवरस्य समीपे विहरति स्म। तदा तस्य पुरतः पुनः देवराजः शक्रः
उपस्थितः भूत्वा तस्य त्यागवृत्तिं प्रशंसन् अवदत्। शक्रोऽहमस्मि देवेन्द्रस्त्वत्समीपमुपागतः, वरं वृणीष्व राजर्षे, यदिच्छसि तदुच्यताम्। एवं उक्तेन राज्ञा नेत्रार्थं प्रार्थिते सति शक्रस्य प्रभावेण आत्मनः सत्यपुण्यबलेन च तस्य प्रथमं एकं चक्षुः प्रतिष्ठितम् अभवत्, ततः द्वितीयमपि। भूयः प्रीतः शक्रः वरम् अददात्। शतयोजनपर्यन्तं शैलानां पारञ्च द्रष्टुं समर्थः भव इति उक्त्वा शक्रः तत्रैव अन्तर्हितः अभवत्। अतः सत्यमेव उक्तम्, धनस्य निस्सारलघोससारो यद्दीयते लोकहितोन्मुखेन, निधानतां याति हि दीयमानम् अदीयमानम् निधनैकनिष्ठम्। अधुना प्रत्येकं वाक्यं सविवरणं पठामः। प्रथमं वाक्यम् अस्ति, अथ एकदा भगवान् बोधिसत्त्वः बहुजन्मार्जितपुण्यफलैः शिवीनां राजा बभूव। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। अथ इति मङ्गलसूचकम् अव्ययपदम् अस्ति, प्रायः कथाप्रसङ्गे अनेन एव प्रारम्भः क्रियते। एकदा इति अव्ययपदम् एकस्मिन् समये इत्यर्थं बोधयति। भगवान् इत्यत्र भगवत् इति तकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् देवः अथवा ईश्वरः। बोधिसत्त्वः इत्यत्र बोधिसत्त्व इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् गौतमबुद्धः। बोधिनः इत्यत्र बुद्धधातुः इन् प्रत्ययः पुल्लिङ्गशब्दः, षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् ज्ञानप्रकाशः। सत्त्वः इत्यत्र सत्त्व इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् बौद्धसन्न्यासी अथवा महात्मा। ज्ञानमाध्यमेन यः मोक्षं प्रति प्रयतते प्रवर्तते वा सः बोधिसत्त्वः इति कथ्यते। बहुजन्मार्जितपुण्यफलैः इत्यत्र बहुजन्म अर्जितपुण्यफलैः इति पदविभागः, अर्थात् बहुभिः जन्मभिः सम्पादित उत्तमफलैः। शिवीनाम् इत्यत्र शिवि इति इकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनम् अस्ति, अर्थात् समुदायविशेषाणाम्। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् नृपः। बभूव इत्यत्र भू इति धातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनं वर्तते, अर्थात् अभवत्। मित्राणि, अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। राजा बभूव अर्थात् राजा अभवत्। कः राजा बभूव? भगवान् बोधिसत्त्वः राजा बभूव। कदा भगवान् बोधिसत्त्वः राजा बभूव? एकदा भगवान् बोधिसत्त्वः राजा बभूव। एकदा भगवान् बोधिसत्त्वः केषां राजा बभूव? एकदा भगवान् बोधिसत्त्वः
शिवीनां राजा बभूवा। एकदा भगवान् बोधिसत्वः कथं शिवीनां राजा बभूवा। एकदा भगवान् बोधिसत्वः पुण्यफलैः शिवीनां राजा बभूवा। एकदा भगवान् बोधिसत्वः कीदृशैः पुण्यफलैः शिवीनां राजा बभूवा। एकदा भगवान् बोधिसत्वः बहुजन्मार्जितपुण्यफलैः शिवीनां राजा बभूवा। अत्र भगवान् इति पदं कस्य कृते प्रयुक्तम्? अत्र भगवान् इति पदं बोधिसत्वः इति पदस्य कृते प्रयुक्तम्। अधुना अग्रिमं वाक्यं पश्यामः। स बाल्यात् एव वृद्धोपसेवी, विनयशीलः, शास्त्रपारङ्गतः च आसीत्। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। सः इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् असौ अथवा बोधिसत्वः। बाल्यात् इत्यत्र बाल्य इति अकारान्तनपुंसकलिङ्गशब्दस्य पञ्चमीविभक्तेः एकवचनम् अस्ति, अर्थात् बाल्यकालात् आरभ्य। वृद्धोपसेवी इत्यत्र वृद्धोपसेविन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, अर्थात् वृद्धानां श्रेष्ठानां च सेवकः। विनयशीलः इत्यत्र विनयशीला इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनं वर्तते, अर्थात् विनम्रतायुक्तः अथवा उत्तमस्वभावयुक्तः। शास्त्रपारङ्गतः इत्यत्र शास्त्रपारङ्गत इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनम् अस्ति, शास्त्रेषु निपुणः इत्यर्थः। आसीत् इत्यत्र अस् धातोः लङ्लकारस्य प्रथमपुरुषस्य एकवचनं वर्तते, अर्थात् अभवत्। अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावं जानीमः। आसीत् अर्थात् अभवत्। कः आसीत्? राजा बोधिसत्वः आसीत्। सः कीदृशः आसीत्? सः वृद्धोपसेवी, विनयशीलः, शास्त्रपारङ्गतः च आसीत्। सः कस्मात् अर्थात् कदा आरभ्य वृद्धोपसेवी, विनयशीलः, शास्त्रपारङ्गतः च आसीत्? सः बाल्यात् एव वृद्धोपसेवी, विनयशीलः, शास्त्रपारङ्गतः च आसीत्। अधुना अग्रिमं वाक्यं पश्यन्तु। जनकल्याणकर्मसुरतः असौ पुत्रवत् प्रजाः पालयति स्म। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। जनकल्याणकर्मसु इत्यत्र जनकल्याणकर्मन् इति नकारान्तनपुंसकलिङ्गशब्दस्य सप्तमीविभक्तेः बहुवचनम् अस्ति, अर्थात् जनहितकार्येषु। रतः इत्यत्र रता इति अकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः एकवचनम् अस्ति, अर्थात् संलग्नः। असौ इत्यत्र अदस् इति सर्वनामपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनं वर्तते, अर्थात् राजा। पुत्रवत् इत्यत्र पुत्रशब्दः वतीप्रत्ययः अस्ति, एतत् अव्ययपदम् अस्ति, तनयसदृशः इत्यर्थः। प्रजाः इत्यत्र प्रजा इति आकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् सामान्यजनान्। पालयति इत्यत्र पाल् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् पालनं करोति। स्म इति अव्ययपदम् अस्ति, अर्थात् था। अधुना प्रश्नोत्तरमाध्यमेन अस्य भावं
ज्ञास्यामः। पालयति स्म अर्थात् पालनं करोति स्म। कः पालयति स्म? असौ अर्थात् राजा पालयति स्म। असौ राजा काः पालयति स्म? असौ राजा प्रजाः पालयति स्म। असौ राजा कथं प्रजाः पालयति स्म? असौ राजा पुत्रवत् प्रजाः पालयति स्म। असौ कीदृशः राजा पुत्रवत् प्रजाः पालयति स्म? जनकल्याणकर्मसुरतः असौ अर्थात् राजा पुत्रवत् प्रजाः पालयति स्म। अधुना अग्रिमं वाक्यं पश्यामः। कारुण्य औदार्यादि सद्गुणोपेतः स नगरस्य समन्ततः धनधान्यसमृद्धाः दानशालाः अकारयत्। अधुना अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। कारुण्य औदार्य आदि सद्गुणैः उपेतः यः असौ कारुण्य औदार्यादि सद्गुणोपेतः इति विग्रहः। कारुण्यम् इत्यत्र करुणायाः भावः कारुण्यम् अर्थात् कृपा। औदार्यम् उदारतायाः भावः औदार्यम् अर्थात् महत्ता। आदि इत्यादि अर्थात् अन्येऽपि गुणाः। सद्गुण उपेतः उत्तमगुणयुक्तः अर्थात् कृपा उदारता इत्यादि उत्तमगुणसहितः इत्यर्थः। सः इत्यत्र तद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते अर्थात् असौ अथवा राजा। नगरस्य इत्यत्र नगर इति अकारान्तनपुंसकलिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति अर्थात् राज्यस्य। समन्ततः इति अव्ययपदं राज्यं परितः इत्यर्थं बोधयति। धनधान्यसमृद्धाः इत्यत्र धनधान्यसमृद्ध इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीया विभक्तेः बहुवचनं वर्तते अर्थात् धनधान्ययुक्ताः। दानशालाः इत्यत्र दानशाला इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः बहुवचनं वर्तते अर्थात् दानसदनानि। अकारयत् इत्यत्र कृ धातुः निचि लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति अर्थात् कारितवान्। अधुना प्रश्नोत्तररूपेण अस्य वाक्यस्य तात्पर्यं जानीमः। अकारयत् अर्थात् कारितवान्। कः अकारयत्? सः बोधिसत्त्वः अकारयत्। सः बोधिसत्त्वः किम् अकारयत्? सः बोधिसत्त्वः दानशालाः अकारयत्। सः बोधिसत्त्वः कीदृशीः दानशालाः अकारयत्? सः बोधिसत्त्वः धनधान्यसमृद्धाः दानशालाः अकारयत्। सः बोधिसत्त्वः कुत्र धनधान्यसमृद्धाः दानशालाः अकारयत्? सः बोधिसत्त्वः नगरस्य समन्ततः धनधान्यसमृद्धाः दानशालाः अकारयत्। कीदृशोपेतः सः बोधिसत्त्वः नगरस्य समन्ततः धनधान्यसमृद्धाः दानशालाः अकारयत्? कारुण्य औदार्यादिसद्गुणोपेतः सः बोधिसत्त्वः नगरस्य समन्ततः धनधान्यसमृद्धाः दानशालाः अकारयत्। अधुना अग्रिमं वाक्यं पश्यामः। तत्र अर्थिनां समूहः अन्नपानवसनरजतसुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य सन्तुष्टः अभवत्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। तत्र इति अव्ययपदं वर्तते अर्थात् तस्मिन् स्थाने। अर्थिनाम् इत्यत्र अर्थिन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः
बहुवचन रूपं वर्तते, अर्थात् याचकानां। समूहः इत्यत्र समूह इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् समुदायः। अन्नपान वसन रजत सुवर्णादिकानि इत्यत्र अन्नम् अर्थात् भोजनम्, पानम् अर्थात् पानीय वस्तु, वसनम् अर्थात् वस्त्रादिकम्, रजतम् अर्थात् चांदी इति हिंद्याम्, सुवर्णादिकानि अर्थात् सुवर्णादीनि, अभीष्टानि इत्यत्र अभीष्ट इति अकारांत नपुंसकलिंग शब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, ईप्सितानि अथवा मनोवांछितानि इत्यर्थः। वस्तूनि इत्यत्र वस्तु इति उकारांत नपुंसकलिंग शब्दस्य प्रथमा विभक्तेः बहुवचनम् वर्तते, अर्थात् द्रव्याणि अथवा पदार्थान्। प्राप्य इत्यत्र प्र उपसर्गः आप् धातुः ल्यप्रत्ययः वर्तते, एतत् अव्ययपदम् अस्ति, अर्थात् लब्ध्वा। संतुष्टः इत्यत्र संतुष्ट इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् संतोषं प्राप्तः अथवा आनन्दितः इति। अभवत् इत्यत्र भूधातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् जातः। अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। संतुष्टः अभवत् अर्थात् आनन्दितः अभवत्। कः संतुष्टः अभवत्? समूहः संतुष्टः अभवत्। केषां समूहः संतुष्टः अभवत्? अर्थिनां समूहः संतुष्टः अभवत्। किं प्राप्य अर्थिनां समूहः संतुष्टः अभवत्? वस्तूनि प्राप्य अर्थिनां समूहः संतुष्टः अभवत्। कानि वस्तूनि प्राप्य अर्थिनां समूहः संतुष्टः अभवत्? अन्नपानवसनरजतसुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य अर्थिनां समूहः संतुष्टः अभवत्। कुत्र अन्नपानवसनरजतसुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य अर्थिनां समूहः संतुष्टः अभवत्? तत्र अर्थात् बोधिसत्वस्य नगरे अन्नपानवसनरजतसुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य अर्थिनां समूहः संतुष्टः अभवत्। अधुना अग्रिमं वाक्यं पश्यामः। राज्ञः दानशीलताम् आकर्ण्य देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। राज्ञः इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः एकवचनं वर्तते, नृपस्य इत्यर्थः। दानशीलताम् इत्यत्र दानशीलता इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् उदारगुणम्। आकर्ण्य इति अव्ययपदं श्रुत्वा इत्यर्थं बोधयति। देशान्तरेभ्योऽपि इत्यत्र देशान्तरेभ्यः अपि इति विच्छेदः। देशान्तरेभ्यः इत्यत्र देशान्तर इति अकारान्त नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् विभिन्नदेशेभ्यः। जनाः इत्यत्र अकारान्तपुल्लिङ्गजनशब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् प्रजाः। तम् इत्यत्र
तद इति दकारांत सर्वनाम पुल्लिंग शब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् अमुम्। देशम् इत्यत्र देश इति अकारांत पुल्लिंग शब्दस्य द्वितीया विभक्तेः एकवचनं अस्ति, अर्थात् राज्यं प्रति अथवा स्थानं प्रति। आयान्ति इत्यत्र आंग उपसर्गः, या धातुः, लट्लकारः, प्रथमपुरुषः, बहुवचनम् अस्ति, अर्थात् आगच्छन्ति। स्म इति अव्ययपदम् अस्ति, अर्थात् थे इति हिन्द्यर्थः। मित्राणि, अधुना प्रश्नोत्तराणि पश्यामः। आयान्ति स्म, के आयान्ति स्म? जनाः आयान्ति स्म। जनाः कुत्र आयान्ति स्म? जनाः तं देशम् आयान्ति स्म। कुतः जनाः तं देशम् आयान्ति स्म? देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। किं कृत्वा देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म? दानशीलताम् आकर्ण्य देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। कस्य दानशीलताम् आकर्ण्य देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म? राज्ञः दानशीलताम् आकर्ण्य देशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। अधुना अग्रिमं वाक्यं पश्यामः। अथ कदाचित् दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। अस्य वाक्यस्य शब्दार्थान् अधुना अवगच्छामः। अथ इति अव्ययपदम् अस्ति, अर्थात् अनन्तरम्। कदाचित् इति अव्ययपदम् एकस्मिन् समये अथवा कदापि इत्यर्थं बोधयति। दानशालासु इत्यत्र दानशाला इति आकारान्तस्त्रीलिङ्गशब्दस्य सप्तमी विभक्तेः बहुवचनम् अस्ति, अर्थात् उपाहारप्रकोष्ठेषु अथवा दानकक्षेषु। विचरन् इत्यत्र वि उपसर्गपूर्वकं चर् धातुः, शत्रुप्रत्ययः, विचरत् इति तकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति। भ्रमन् इत्यर्थः। सः इत्यत्र तद् इति दकारान्तसर्वनामशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् असौ बोधिसत्त्वः। राजा इत्यत्र राजन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् नृपः अथवा राजा बोधिसत्त्वः। बहुधनलाभेन इत्यत्र बहुधनलाभ इति अकारान्तपुल्लिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् अधिकधनप्राप्त्या। सन्तुष्टानाम् इत्यत्र सन्तुष्ट इति अकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनम् अस्ति, अर्थात् सन्तोषयुक्तानाम्। अर्थिन् इति नकारान्तपुल्लिङ्गशब्दस्य षष्ठी विभक्तेः बहुवचनम् अस्ति। याचकानाम् इत्यर्थः। विरलसङ्ख्याम् इत्यत्र विरलसङ्ख्या इति आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् न्यूनसङ्ख्याम्। विलोक्य इति अव्ययपदं दृष्ट्वा इत्यर्थं बोधयति। अचिन्तयत् इत्यत्र चिन्त् धातुः, निचि लङ्लकारः, प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् विचारितवान्। अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावं जानीमः। अचिन्तयत् अर्थात् चिन्तितवान्।
कः अचिन्तयत्? स राजा अचिन्तयत्। स राजा कुत्र अचिन्तयत्? स राजा दानशालासु अचिन्तयत्। स राजा किं कृत्वा अचिन्तयत्? स राजा विलोक्य अचिन्तयत्। स राजा कां विलोक्य अचिन्तयत्? स राजा विरलसङ्ख्यां विलोक्य अचिन्तयत्। स राजा केषां विरलसङ्ख्यां विलोक्य अचिन्तयत्? स राजा अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। स राजा कीदृशानां अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्? स राजा सन्तुष्टानां अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। स राजा केन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्? स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। किं कुर्वन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्? विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। कुत्र विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्? दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। अथ कदा दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्? अथ कदाचित् दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थिनां विरलसङ्ख्यां विलोक्य अचिन्तयत्। अधुना अग्रिमं वाक्यं पश्यामः। मम अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। मम इत्यत्र अस्मत् इति दकारान्तसर्वनामशब्दस्य षष्ठीविभक्तेः एकवचनम् अस्ति, अर्थात् बोधिसत्त्वस्य। अर्थिनः इत्यत्र अर्थिन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः बहुवचनं वर्तते, अर्थात् याचकाः। धनलाभमात्रेण इत्यत्र धनलाभमात्रा इति अकारान्तनपुंसकलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनं वर्तते, अर्थात् धनप्राप्तिद्वारा एव। सन्तोषम् इत्यत्र सन्तोष इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनं वर्तते, अर्थात् आनन्दम्। भजन्ते इत्यत्र भज धातुः आत्मनेपदं लट्लकारः प्रथमपुरुषः बहुवचनं वर्तते, अर्थात् मोदन्ते अथवा प्राप्नुवन्ति। अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावं जानीमः। भजन्ते अर्थात् प्राप्नुवन्ति। के भजन्ते? अर्थिनः तु भजन्ते। अर्थिनः तु कं भजन्ते? अर्थिनः तु सन्तोषं भजन्ते। अर्थिनः तु केन सन्तोषं भजन्ते? अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते। कस्य अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते? मम अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते। अत्र मम इति पदं कस्य कृते प्रयुक्तम् अस्ति? अत्र मम इति पदं राज्ञः कृते प्रयुक्तम् अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। नूनं ते दानवीराः सौभाग्यशालिनः यान् याचकाः शरीरस्य अङ्गानि अपि याचन्ते। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। नूनम् इति अव्ययपदम् अस्ति, अर्थात् अवश्यम्। ते इत्यत्र
तद इति दकारांत सर्वनाम शब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् सर्वे दातारः। दानवीराः इत्यत्र दानवीरा इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः बहुवचनम् वर्तते, अर्थात् उदारजनाः। सौभाग्यशालिनः इत्यत्र सौभाग्यशालिन इति नकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् भाग्यवन्तः। यान इत्यत्र यद इति दकारांत सर्वनाम पुल्लिंग शब्दस्य द्वितीया विभक्तेः बहुवचनम् वर्तते, दातृजनान् प्रति इत्यर्थः। याचकाः इत्यत्र याचका इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः बहुवचनम् वर्तते, अर्थात् अर्थिनः। शरीरस्य इत्यत्र शरीरा इति अकारांत नपुंसकलिंग शब्दस्य षष्ठी विभक्तेः एकवचनम् वर्तते, देहस्य इत्यर्थः। अंगानि इत्यत्र अंग इति अकारांत नपुंसकलिंग शब्दस्य द्वितीया विभक्तेः बहुवचनम् वर्तते, अर्थात् अवयवान्। याचन्ते इत्यत्र याच् धातुः आत्मनेपदम् लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् याचनां कुर्वन्ति। अधुना अस्य वाक्यस्य भावं प्रश्नोत्तरमाध्यमेन ज्ञास्यामः। याचन्ते अर्थात् याचनां कुर्वन्ति। के याचन्ते? याचकाः याचन्ते। याचकाः किं याचन्ते? याचकाः अंगानि याचन्ते। याचकाः कस्य अंगानि याचन्ते? याचकाः शरीरस्य अंगानि याचन्ते। ते के? यान् याचकाः शरीरस्य अंगानि याचन्ते? नूनं ते दानवीराः। यान् याचकाः शरीरस्य अंगानि याचन्ते? नूनं ते दानवीराः। कीदृशाः? यान् याचकाः शरीरस्य अंगानि याचन्ते? नूनं ते दानवीराः। सौभाग्यशालिनः। यान् याचकाः शरीरस्य अंगानि याचन्ते। अधुना अग्रिमं वाक्यं पश्यामः। एवं राज्ञः स्वेषु गात्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्माण्डं व्याकुलं संजातम्। अस्य वाक्यस्य शब्दार्थान् अवगच्छामः। एवं इति अव्ययपदम् अस्ति, अर्थात् एवं प्रकारेण। राज्ञः इत्यत्र राजन् इति नकारांत पुल्लिंग शब्दस्य षष्ठी विभक्तेः एकवचनम् अस्ति, अर्थात् नृपस्य। स्वेषु इति विशेषणपदम् अस्ति, अर्थात् आत्मीयेषु। गात्रेषु इत्यत्र गात्रा इति अकारांत नपुंसकलिंग शब्दस्य सप्तमी विभक्तेः बहुवचनम् अस्ति, शरीरावयवेषु इत्यर्थः। निरासक्तिम् इत्यत्र निरासक्ति इति इकारांत स्त्रीलिंग शब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् निर्मोहम्। विज्ञाय इत्यत्र वि उपसर्गः ज्ञाधातुः अस्ति। एतत् अव्ययपदं वर्तते, अर्थात् ज्ञात्वा। सकलम् इति अव्ययपदं सर्वम् इत्यर्थं बोधयति। ब्रह्माण्डम् इत्यत्र ब्रह्माण्डा इति अकारांत नपुंसकलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् लोकम्। व्याकुलम् इत्यत्र व्याकुला इति अकारांत नपुंसकलिंग शब्दस्य प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् विस्मितम्। संजातम् इत्यत्र सम् उपसर्गः, जन् धातुः, क्त प्रत्ययः, नपुंसकलिंग प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अभवत्। मित्राणि, अधुना प्रश्नोत्तरमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। व्याकुलं संजातम् अर्थात् विस्मितम् अभवत्। किं व्याकुलं संजातम्? सकलं ब्रह्माण्डं
व्याकुलं संजातं। किं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं? निरासक्तिं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं। केषु निरासक्तिं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं? गात्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं। कस्य गात्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं? राज्ञः स्वेषु गात्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्मांडं व्याकुलं संजातं। मित्राणि, एतावता वयं दशमकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य नास्ति त्यागसमं सुखम् इति चतुर्थपाठस्य प्रथमं भागं पठितवन्तः। अस्य पाठस्य द्वितीयभागस्य अनुशिक्षणे पुनः मिलामः। धन्यवादः।